सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वयं 50 श्लोकान् पठितवन्तः। यः 5 आसन् 46तः 50 पर्यन्तम्। अद्य अग्रिम श्लोकं प्रति वयं गच्छामः। सर्वे शृण्वन्तः सन्ति इति भावयामि। इतोपि केचन आगच्छन्तः सन्ति। अस्तु, वयम् आरम्भं कुर्मः। दिनेषु अतीतेषु छात्रसंख्या न्यूना भवति इव भाति अत्र। चिन्ता नास्ति। अस्तु, 51तमः श्लोकः। परदारान् परद्रव्यं परिवादं परस्य च परिहासं गुरोस्थाने चापल्यं च विवर्जयेत्। अत्र पदविभागः। परदारान् परद्रव्यं परिवादं परस्य च परिहासं गुरोः स्थाने चापल्यं च विवर्जयेत्। परदारान् परद्रव्यं। स्लाइड्स् दृश्यते खलु? आं भगिनि, दृश्यते। धन्यवादः। अस्तु, परदारान् परद्रव्यं परिवादं परस्य च परिहासं गुरोः स्थाने चापल्यं च विवर्जयेत्। अत्र सर्वत्र पदविभागः कृतः एव अस्ति। कुत्रापि अत्र विभागः करणीयः नास्ति। परदारान् परद्रव्यं परिवादं परस्य च परिहासं गुरोः स्थाने चापल्यं च विवर्जयेत्। कठिनपदार्थः अस्ति। दाराः, पत्नी, द्रव्यं, सम्पत्, यत्किमपि सम्पत् भवितुमर्हति। परिवादः निन्दनं, चापल्यं चपलता सेव। अस्तु, इदानीम् अन्वयं पश्यामः। परदारान् परद्रव्यम्। अत्र अन्वयः अपि तथैव अस्ति, सामान्यतः क्रमेण एव अस्ति। परदारान् परद्रव्यं परस्य परिवादम्। अत्र परिवादं परस्य च इति अस्ति। परस्य परिवादं परिहासं च त्यजेत्। तत्र विवर्जयेत् इति अस्ति। वर्जयेत्, वर्जयेत् अथवा विवर्जयेत्, वि इति उपसर्गः। विवर्जयेत् त्यजेत् इति अर्थः। गुरोः स्थाने चापल्यं च विवर्जयेत्। पृथक् स्पष्ट प्रतिपत्त्यर्थं पृथक् वाक्यं लिखितम्। एवमपि वक्तुं शक्यते। परस्य परिवादं गुरोः स्थाने चापल्यं च विवर्जयेत् इत्यपि वक्तुं शक्यते। एकवाक्येनापि वक्तुं शक्यते। अत्र त्यजेत् वर्जयेत् इत्येव अर्थः। अतः परदारान् परद्रव्यं परस्य परिवादं परिहासं गुरोः स्थाने चापल्यं च विवर्जयेत् इत्यपि वक्तुं शक्यते। अतः अत्र इतोपि स्पष्टं भवतु इति अत्र एवं लिखितं। परदारान् परद्रव्यं परस्य परिवादं परिहासं च त्यजेत् अथवा वर्जयेत् गुरोः स्थाने चापल्यं च वर्जयेत्। एवमपि वक्तुं शक्यते। एकेन वाक्येनापि अन्वयं कर्तुं शक्नुमः। स्पष्टता भवतु इति अत्र वाक्यद्वयं कल्पितम् अस्माभिः। अन्वयः। किं किं वर्जयेत् अथवा किं किं त्यक्तव्यम् इत्युक्ते परदारान्। अत्र परदाराः इत्युक्ते पत्नी, परपत्नी, परस्त्री इत्यर्थः। दाराः इति नित्य बहुवचनं तत्, अतः दाराः इति। एवं दारा यथा आकारान्त स्त्रीलिंग रमा रमे रमाः इति तथा नास्ति। अत्र केवलं बहुवचनरूपम् एव भवति दाराः इति। दाराः इत्युक्ते पत्नी इत्यर्थः, नित्य बहुवचने तस्य प्रयोगः। परदारान् नाम परस्त्रीं परमहिलाम् इत्यर्थः। तत् वर्जयेत् त्यक्तव्यम्। परद्रव्यम् अन्येषां धनं वा सम्पत्तिः भूमिः आभरणं यत्किमपि स्यात् परद्रव्यम्। अतः सम्पत्ति इति लिखितम्। एतत् सर्वमपि सम्पत् एव भवति। भूमिः स्यात् अथवा किमपि तस्य वस्तु द्रव्यं तत् परश्च
च परस्य परिवादं, परिवादः इत्युक्ते निन्दनं, परनिन्दनं न कर्तव्यं, त्यक्तव्यम् इत्यर्थः। परस्य परिवादं च, इतरेषां निन्दनं। परिहासं, परिहासः इत्युक्ते इदानीं कदाचित् आरोग्यकरः विनोदः चेत् सर्वे वयं तुष्यामहे, आनन्दम् अनुभवामः, एन्जाय् कुर्मः। किन्तु परिहासः इत्युक्ते कदाचित् कुचोद्यम् इति उच्यते, एवम् अन्यान् दृष्ट्वा उपहासः, व्यङ्ग्येन हासः, तादृश उपहासः तत् न कर्तव्यः। इतरेषां किं वदामः, हर्ट् भवति इति, तेषाम् अत्यन्तं दुःखं भवति, अतः तादृशपरिहासः न कर्तव्यः इति। गुरोः स्थाने चापल्यं, चापल्यं चञ्चलता इत्यपि वक्तुं शक्यते, अथवा चपलता इत्युक्ते गुरोः सविधे, गुरोः स्थाने गौरवं दर्शनीयं, तत्र अस्माकं चञ्चलबुद्धिः, चपलता, कपिचेष्टा इत्यादि न करणीयम् इति। तादृशं वर्जयेत्, वर्जनीयं, त्यक्तव्यं, त्यजेत् इति तात्पर्यं। पुनरपि, परदारान्, परद्रव्यं, परस्य परिवादं, परस्य अन्यस्य परिवादं, निन्दनं अथवा तेषां विषये अपभाषणम् इत्यादि सर्वमपि अत्र अन्तर्भवति। परिवादम् इत्युक्ते निन्दनं, निन्दनं नाम अपभाषणम् इति किमपि भवितुम् अर्हति। एवं परिहासं, गुरोः स्थाने चापल्यं च विवर्जयेत्, एतत् सर्वमपि त्यक्तव्यम्। तत्र विवर्जयेत् इति क्रियापदं विधिलिङ्गलकारः प्रथमपुरुषः एकवचने, त्यागे इत्यर्थे। वृजी, वृजी इति धातुः भवति, विवर्जयेत् इति विधिलिङ्गलकारस्य प्रथमपुरुषः एकवचनं। सर्वं एकमेव क्रियापदम् अस्ति। विवर्जयेत् इत्युक्ते त्यजेत् इति अत्र लिखितमस्ति, एषः भिन्नधातुः भवति, त्यजेत्। अत्र वर्जयेत्, वर्जयेत् अथवा विवर्जयेत् समानः अर्थः। अत्र तु छन्दसः अनुगुणं विवर्जयेत् इति क्रियापदम्, प्रथमपुरुषः एकवचनं। कठिनपदार्थाः लिखिताः सन्ति। भावार्थः, अन्यस्य भार्याम्, अत्र दाराः इति अस्ति, पत्नी एवं भार्या, पर्यायपदम् एतत्। अन्यस्य, परस्य भार्यां नाम पत्नीं, परद्रव्यम्, अन्यस्य सम्पत्तिं, परस्य द्रव्यम्, अन्यस्य सम्पत्तिं, परस्य परिवादम्, अन्यस्य निन्दनम्, अपि च गुरुविषये परिहासं, चपलतां, गुरुविषये परिहासम् इति अत्र अस्ति, सर्वेषां विषयेपि भवितुम् अर्हति, अत्र एवमपि अन्वयं कर्तुं शक्नुमः। अपि च चापल्यं, चाञ्चल्यं, चपलतां च त्यजेत्, त्यक्तव्यम् इत्यर्थः इति अस्य भावार्थः। परदारान्, परद्रव्यं, परिवादं, परस्य च, परिहासं गुरोस्थाने, चापल्यं च विवर्जयेत्। सर्वेषाम् कः विवर्जयेत्, यः एवं सम्यक् सज्जनः भवितुम् इच्छति तेन त्यक्तव्यम्, अस्माभिः सर्वैः अनुसरणीयः अंशः। अग्रे गच्छामः। गुरोः इति षष्ठी विभक्ति एकवचनं। द्विपञ्चाशत्तमः श्लोकः। परोपकरणं येषां जागर्ति हृदये सतां, नश्यन्ति विपदस्तेषां सम्पदः स्युः पदे पदे। परोपकार विषये, विद्यायाः विषये एवं बहवः श्लोकाः आयान्ति, आगच्छन्ति। बहून् श्लोकान् वयं पठितवन्तः, सुभाषितानि पठितवन्तः। अत्र पुनरपि परोपकार विषये अस्ति। परोपकरणं येषां जागर्ति हृदये सतां, नश्यन्ति विपदस्तेषां सम्पदः स्युः पदे पदे। अत्र विपदः तेषाम् इत्यत्र पदविभागः, अन्यत् सर्वं पदानि विभक्तानि एव वर्तन्ते। विपदः तेषां, परोपकरणं
परोपकारः इति परोपकरणम् इत्युक्ते परेषाम् उपकारकरणम् इति अर्थः। परोपकरणं येषां जागर्ति हृदये सतां, सताम् इत्युक्ते सज्जनानाम् इत्यर्थः। सतां यथा भवच्छब्दः, भवान् भवन्तौ भवन्तः, षष्ठी विभक्ति बहुवचनं भवतां, तथैव सताम् अत्र सतां, सन् सन्तौ सन्तः, षष्ठी विभक्ति बहुवचनं सताम् इति सज्जनानाम् इत्यर्थः। परोपकरणं येषां जागर्ति हृदये सतां, येषां सताम् इति एवम् अन्वयः। नश्यन्ति विपदः तेषाम्, अत्र पदविभागः। विपदः तेषां, विपदस्तेषां, विपदः तेषां, सम्पदः स्युः पदे पदे। पदे पदे इत्युक्ते प्रतिपदं, दिने दिने प्रतिदिनम् इति पदे पदे प्रतिपदम्। नश्यन्ति विपदः तेषां, सम्पदः स्युः पदे पदे। अत्र विपदः सम्पदः, विपत् विपदौ विपदः, सम्पत् सम्पदौ सम्पदः, बहुवचनमस्ति। विपदः नश्यन्ति, सम्पदः भविष्यन्ति, स्युः इति। केषां? सतां। पदविभागं पुनरपि एकवारं पश्यामः। अत्र सर्वं सरलम् अस्ति इत्यतः अत्र सतां सत्पुरुषाणां सज्जनानाम् इति दत्तमस्ति। नश्यन्ति नाशं प्राप्नुवन्ति, परोपकरणं येषां जागर्ति, येषां हृदये तद्विषये जागरणं भवति इति। हृदये सतां नश्यन्ति विपदः तेषां, सम्पदः स्युः पदे पदे। अत्र अन्वयं पश्यामः। येषां सतां हृदये, अत्र अस्ति परोपकरणं येषां जागर्ति हृदये सतां, येषां सतां हृदये, तदेव अत्र अस्ति। येषां सतां हृदये नाम येषां तेषाम् इति। यत्तत् एतत् सर्वं युगलपदं, यत्र तत्र, यः सः, या सा, यत्तत्, येषां तेषां, यस्य तस्य, एवं येषां तेषां। येषां सतां हृदये परोपकरणं जागर्ति, येषां सतां हृदये परोपकरणं जागर्ति, येषां सज्जनानां मनस्सु अन्तःकरणे सदा परोपकारविषये चिन्तनं भवति, जागरणम् अथवा जागरूकता, तद्विषये अलर्ट् भवन्ति, सदा परोपकारः कर्तव्यः इति ये चिन्तयन्ति, अथवा येषाम् अन्तरङ्गे एतद्विषये चिन्तनम् अस्ति, तेषां जनानाम् इत्यर्थः। तेषां विपदः नश्यन्ति, तेषां विपदः नश्यन्ति। केषाम् इत्युक्ते एतेषां, येषां हृदये परोपकारभावः अस्ति तेषाम् इत्यर्थः। तेषां विपदः नश्यन्ति, विपदः इत्युक्ते कष्टानि, विपत् विपदौ विपदः, कष्टानि नाशं प्राप्नुवन्ति, लयं गच्छन्ति सत्पुरुषाणां। तेषां अत्र तेषामस्ति। सम्पदः पदे पदे स्युः, प्रतिपदं नाम निरन्तरं सम्पदः आगच्छन्ति, उद्भवन्ति। विपदः नश्यन्ति, सम्पदः आगच्छन्ति। केषां? सत्पुरुषाणां। केषां सत्पुरुषाणां? येषां हृदये परोपकारभावः सदा जागर्ति वा जागृतः भवति, तेषां सज्जनानाम्, अत्र सताम् इति अस्ति, तेषां सत्पुरुषाणां विपदः नश्यन्ति, पदे पदे सम्पदः स्युः, सम्पदः आगच्छन्ति। अतः अत्र परोपकारस्य निरूपणं कृतम्। परोपकारस्य वैशिष्ट्यम् अथवा प्रामुख्यं प्रतिपादितम् अस्मिन् श्लोके। परोपकारः कर्तव्यः इति। स्युः, स्यात् स्यातां स्युः, विधिलिङ्गलकारः, सम्भावनायां लिङ्गपि तस्मिन् अर्थेपि भवति। स्यात् स्यातां स्युः इति बहुवचनं, प्रथमपुरुषः बहुवचनं। जागर्ति एतद् एकवचनं, परोपकरणं जागर्ति,
सताम् नश्यन्ति नश्यति नश्यतः नश्यन्ति इति लट्लकारः प्रथमपुरुषः बहुवचनं कानि नश्यन्ति अथवा अत्र काः इति वक्तव्यं विपदः नश्यन्ति सम्पदः स्युः इति अस्य तात्पर्य भावार्थं पश्यामः येषां सत्पुरुषाणां हृदये परोपकारः भावः सदा भवति तेषां कष्टानि नाशं प्राप्नुवन्ति लयं गच्छन्ति इति प्रतिक्षणं तेषां सम्पदः वर्धन्ते अत्र स्युः पदे पदे इति अस्ति सम्पदः पदे पदे स्युः प्रतिक्षणं प्रतिपदम् इत्युक्ते स्टेप् इति अपि वदामः प्रतिक्षणम् इत्यपि वक्तुं शक्यते सदा निरन्तरं सम्पदः वर्धन्ते तेषां केषाम् इत्युक्ते सत्पुरुषाणां केषां सत्पुरुषाणाम् इत्युक्ते येषाम् अन्तरङ्गे परोपकारभावः वर्तते तेषाम् इत्यर्थः तेषां विपदः नश्यन्ति सम्पदः आगच्छति अतः सम्पत्प्राप्तिः भवितव्या चेत् परोपकारः कर्तव्यः इत्यपि चिन्तयितुं शक्यते एवं परोपकरणं येषां जागर्ति हृदये सतां नश्यन्ति विपदस्तेषां सम्पदः स्युः पदे पदे विपदः तेषां विपदस्तेषाम् इति विसर्गसन्धिः विपदः तेषां विपदस्तेषाम् अग्रे गच्छामः 53तमः श्लोकः परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं मित्रं विषकुम्भं पयोमुखम् परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं मित्रं विषकुम्भं पयोमुखम् परोक्षे कार्यहन्तारं पदविभागः परोक्षे कार्यहन्तारम् एकमेव पदं यः कार्यं नाशयति मारयति इति सम्यक् न भवति नाशयति सः कार्यहन्ता तं परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं अत्र पदविभागः वर्जयेत् तादृशं मित्रं विषकुम्भं पयोमुखम् विषकुम्भं पयोमुखम् अत्र पश्यन्तु परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं वर्जयेत् तादृशं मित्रं विषकुम्भं पयोमुखम् अत्र कठिनपदार्थं वयं प्रथमं पश्यामः हन्ता हन्ता नाशयिता मारयिता अपि भवति यथा हन्ति हन्ति इति पूर्वतन कदाचित् श्लोके आगतं हन्ति हतः घ्नन्ति इति हन्ति इत्युक्ते मारयति एकवचनं हन्ति इति हन्ता इत्युक्ते यः हन्ति सः हन्ता यथा गन्ता कर्ता इति भवति तथा एषः हन्ता नाशयिता इत्यर्थः नाशनकर्ता इत्यर्थः हन्ता अतएव हन्ता हन्तारौ हन्तारः हन्तारम् इति द्वितीया विभक्तिः एकवचनं हन्तृशब्दः ऋकारान्तः पुल्लिङ्गः हन्तृशब्दः यथा पितृशब्दः भ्रातृशब्दः भवति तद्वत् ऋकारान्तः पुल्लिङ्गः कार्यहन्तृशब्दः ऋकारान्तः पुल्लिङ्गः कार्यहन्तृशब्दः कार्यहन्ता कार्यहन्तारौ कार्यहन्तारः कार्यहन्तारम् इति द्वितीया विभक्तिः एकवचनं कार्यस्य नाशं यः करोति तम् इत्यर्थः हन्ता नाशयिता वर्जयेत् त्यजेत् पूर्वतनश्लोकेऽपि आगतः वर्जयेत् विवर्जयेत् इति आगतं पयः दुग्धम् एतदपि ह्यः आगतमासीत् पयप्पानं भुजङ्गानाम् इति ह्यः श्लोकः आसीत् पयः दुग्धम् परोक्षे कार्यहन्तारम् अन्वयमेव पश्यामः वयं परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं मित्रं प्रियवादिनं मित्रं कार्यहन्तारं मित्रम् इत्यस्य विशेषणम् एतत्
कीदृशः कीदृशं मित्रम् इति नपुंसकलिङ्ग् इत्युक्ते प्रियवादिनं मित्रं वर्जयेत्। स कथम् इत्युक्ते पयोमुखं विषकुम्भम् इव तादृशं मित्रं वर्जयेत्। एकं मित्रमस्ति, मित्रम् इति नपुंसकलिङ्गम् अथवा स्नेहितः इति वदामः, एकः अस्ति। स किं करोति? मित्रं परोक्षे कार्यहन्ता अस्ति, किन्तु प्रत्यक्षे प्रियवादी अस्ति। सः यश्च स्नेहितः अस्ति, यस्य च मैत्री अस्ति अस्य, सः प्रत्यक्षे यदा पुरतः मिलति अथवा समीपे तिष्ठति, सः किम् अत्यन्तं प्रियं भाषते, सुमधुरं भाषते, मधुराणि वचनानि भाषते। स अत्यन्तं प्रियसुहृत्, सुहृत् इत्युक्ते मित्रम् इति अस्माभिः मन्तव्यं, ज्ञातव्यं। प्रत्यक्षे सः प्रियवादी, प्रियवादी इत्युक्ते प्रियं वदति, सः प्रियवादी। तम् इत्युक्ते प्रियवादिनं। किन्तु परोक्षे वयं वदामः किल, डैरेक्ट्लि इन्डैरेक्ट्लि इति। परोक्षे किं करोति सः? पृष्ठतः तस्य कार्यं नाशयति। पुरतः मित्रमिव व्यवहरति, पृष्ठतः शत्रुः इव व्यवहरति सः। अतः परोक्षे तदीयं कार्यं नाशयति। अतः परोक्षे कार्यहन्तारं, प्रत्यक्षे प्रियवादिनं मित्रम् इति अत्र अन्वयः। मित्रं तादृशं मित्रं तत्सदृश यः एवम् अस्ति तादृशं मित्रं वर्जयेत्, त्यक्तव्यं, स दूरे स्थापनीयः, तस्य सम्पर्कः न करणीयः। कथमिव इत्युक्ते एकम् उदाहरणं, दृष्टान्तः। पयोमुखं विषकुम्भम् इव। पयोमुखं विषकुम्भम्, अत्र पयः इत्युक्ते लिखितमस्ति दुग्धम्। एकः कुम्भः अस्ति अथवा घटः इति वक्तुं शक्यते। कुम्भः, तत्र पूर्णं विषम् अस्ति, किन्तु उपरितनभागे एकं लेयर् इति वदामः खलु, उपरितनभागे किमस्ति? पयः दृश्यते, दुग्धं दृश्यते, क्षीरं दृश्यते। वयं किं मन्यामहे? एतद् पूर्ण कुम्भे पूर्णं क्षीरमस्ति इति वयं चिन्तयामः, किन्तु तस्य अन्तः विषमस्ति। अतः अत्र परोक्षे कार्यहन्ता अस्ति किल। विषं किं करोति? अस्मान् नाशयति। पयः किं करोति? अस्माभ्यं सुखं ददाति। अत्र प्रत्यक्षे किं दृश्यते? प्रियवादी मित्रम् इव दृश्यते। प्रत्यक्षं किं दृश्यते? पयः दृश्यते, उपरितनभागे कुम्भे क्षीरं दृश्यते। सद् बहु उत्तमम् इति वयं चिन्तयामः, मन्यामहे, किन्तु अन्तः किमस्ति? विषमेव भवति। अत्रापि तस्य मित्रस्य परोक्षे पृष्ठतः तस्य कीदृशं दुष्टचिन्तनं भवति? सः कार्यस्य हन्ता अस्ति, एतस्य सहायकः नास्ति, सः एतस्य विघ्नमेव उत्पादयति, तादृशम् अस्ति। अत्रापि विषमेव, विषमित्युक्ते तद् अस्माकं हानिकारकम् अस्ति। यथा विषकुम्भं, पयोमुखं विषकुम्भं वयं त्यजामः, तद्वत् एतत् मित्रमस्ति खलु, परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनं मित्रं वर्जयेत्, त्यक्तव्यं, दूरे स्थापनीयः, तस्य सम्पर्कः न कर्तव्यः इति तात्पर्यम्। तत्र किमस्ति? मित्रं पयोमुखं विषकुम्भं, वस्तुतः विषकुम्भमेव तद्, केवलम् उपरि किञ्चित् मात्रं तत्र पयः अस्ति, दुग्धमस्ति। दर्शनमात्रेण दुग्धमिति भाति। अत्रापि दर्शनमात्रेण मित्रं सुहृत्, उत्तमसुहृत् इति भाति, किन्तु सः सुहृत् न, परोक्षे कार्यं नाशयति। अत्रापि पयः अस्ति उपरि, किन्तु अन्तः विषमेव अस्ति। अतः विषकुम्भस्य साम्यम् उक्तम् अत्र। यः परोक्षे कार्यं नाशयति तस्य विषकुम्भस्य साम्यम् उक्तम् अस्मिन् श्लोके। तादृशं मित्रं वर्जयेत्, तादृशः स्नेहितः अस्माभिः परित्यक्तव्यः, दूरे स्थापनीयः। वर्जयेत् इति पूर्वम् आगतं विधिलिङ्गलकारः प्रथमपुरुषः, एकवचनं विषकुम्भं पयोमुखम्। पयोमुखम् इत्युक्ते उपरितनभागे, मुखभागे
पयः दृश्यते इति तथा अर्थः। इदानीं तत्र भावार्थः। यः परोक्षे कार्यं नाशयति प्रत्यक्षं प्रियं वचनं च भाषते। परोक्षे कार्यं नाशयति किन्तु यदा प्रत्यक्षम् अस्माकं समीपे भवति अत्यन्तं प्रियं वाक्यं वचनं च भाषते। भाषते इत्युक्ते वदति। तादृशं मित्रं दूरे स्थापनीयं। कथमिव इति दृष्टान्तः। दुग्धस्य आवरणयुक्तं विषकुम्भम् इव। यथा दुग्धेन आवरणयुक्तं विषकुम्भं वयं दूरे स्थापयामः, तस्य स्पर्शं न कुर्मः, तद्वत् इदं मित्रम् अस्माभिः दूरे स्थापनीयम् इति तात्पर्यम्। कार्यहन्तारम् अग्रे गच्छामः। चतुश्चत्वारिंशत्तमः क्षम्यतां 54तमः श्लोकः। पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयं। भवति इति क्रियापदम् अत्र नास्ति कुत्रापि, अतः अन्वये अत्र भवति इति लिखितमस्ति। अध्याहारः करणीयः। पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम्। अत्र शिशिरात् भयं दुर्जनात् भयम् अत्र पदविभागः। अन्यानि सर्वाणि पदानि विभक्तानि एव सन्ति। पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम्। केषां केषां भयं भवति, केषां भयं भवति, कस्मात् भयं भवति इति अत्र अस्ति। चत्वारः पादाः। पदविभागः कृतः एव अस्ति। पादपः, अत्र पादपः इति अस्ति। पादपः वृक्षः, तरुः इत्यर्थः। पादपः वृक्षः। पादैः पिबति इति पादपः। अनन्तरं पद्मम् इत्युक्ते कमलम्। अन्यत् किम् अस्ति? वातः इत्युक्ते वायुः, पर्वतः इत्युक्ते नगः, ज्ञायते। दुर्जनात् भयं। सरलानि सन्ति पदानि। पादपानाम् अत्र अन्वयः। पुनरपि अत्र पदविभागं पठामि। पादपानां भयं वातात् पद्मानां शिशिरात् भयं पर्वतानां भयं वज्रात् साधूनां दुर्जनात् भयम्। पादपानां वातात् भयं प्रथमपादः। पादपानां वातात् भयं। पादपानां भयं भवति। पादपः इत्युक्ते वृक्षः। वृक्षाणां भीतिः जायते। भयं, भीतिः इत्युक्ते स्त्रीलिङ्गं, भयम् इति नपुंसकलिङ्गं। पादपानां वातात् भयं भवति। कस्मात् भयं भवति? वातात् भयं भवति। यदि महान् वायुः भवति तर्हि कदाचित् पादपस्य पतनं भवति अथवा तस्य क्लेशाः भवन्ति। अतः पादपानां वातात् भयं। कस्मात् भयम् इत्युक्ते वातात् भयं। यथा भय भीति इत्यादि प्रयोगे पञ्चमी भवति, तदर्थमेव वातात् इति भयं, वातात् भयम् इति अस्ति। पद्मानां शिशिरात् भयं। कमलानि भवन्ति, पद्मानि। शिशिरकाले, शैत्यकाले, शिशिर इत्युक्ते शैत्यं, विंटर्। शिशिरात् काले पद्मानि किञ्चित् नष्टानि भवन्ति, तेषां किञ्चित् क्लेशः जायते। कोमलानि सुकोमलानि पुष्पाणि भवन्ति। एतेषां पद्मानां कमलपुष्पाणां शिशिरात् भयं भवति। पद्मानां कस्मात् भयम् इत्युक्ते शिशिरात् भयं। पद्मानां शिशिरात् भयं। पर्वतानां वज्रात् भयम् अत्र अस्ति। पर्वतानां वज्रात् भयम्। एतदर्थं चित् कथा एव अस्ति, सर्वे जानीयुः इति चिन्तयामि। किमर्थं वज्रात् भयं पर्वतस्य इति? साधूनां दुर्जनात् भयं।
साधवः ये सन्ति नाम अत्र साधवः इत्युक्ते सज्जनाः इत्यर्थः। साधूनां दुर्जनात् भयं, दुष्टजनात् ते भीताः भवन्ति। यतः दुष्टजनाः यदा कदापि यत्किमपि कर्तुमर्हन्ति, अतः सज्जनानां कस्मात् भयं भवति इत्युक्ते दुर्जनात् भयं भवति। दुर्जनेभ्यः ते भीताः भवन्ति साधवः, सत्पुरुषाः। अत्र पर्वतानां भयं वज्रात्। इन्द्रः वज्रा जानन्ति प्रायः, अतः मया बहु वक्तव्यं न स्यात्। कदाचित् सः पर्वतानाम् एवं पक्षाः आसन्, ते डयन्ते स्म इति कचित् ग्रन्थेषु काव्येषु श्रूयते। ते पक्षिणः एव डयनं कृत्वा कृत्वा कुत्रपि गत्वा एवं नगरस्य उपरि गृहस्य उपरि उपविशन्ति स्म पर्वताः। तदा जनानां पीडा भवति, गृहाणि पतन्ति, जनाः मृताः भवन्ति। ते सर्वे गत्वा देवता अन्ये सर्वे गत्वा इन्द्रं प्रार्थितवन्तः। तदा गत्वा इन्द्रः सर्वेषां पर्वतानां पक्षं स्वस्य वज्रायुधेन कर्तितवान्। तद्दिनादारभ्य पर्वताः न चलन्ति, न डयन्ते, तत्र तत्रैव उपविष्टाः सन्ति इति तत्र शृणुमः वयं काव्येषु। तथापि कश्चन पर्वतः तत्र सुन्दरकाण्डे आगच्छति, चम्पूरामायणे पठामः। मैनाकपर्वतस्य कथा आगच्छति। यदा हनुमान् सीतान्वेषणार्थं लङ्कां गच्छति, मैनाकपर्वतः समुद्रात् उत्थाय उपरि आगच्छति। यतः सः मैनाकः इन्द्रात् भीतः समुद्रस्य अन्तः गत्वा उपविष्टः आसीत्। तस्य पक्षं कर्तयितुम् इन्द्रः न शक्तः इति एवं तत्र वाक्यानि सन्ति, विषयाः ज्ञायन्ते। एवम् अतः पर्वताः भीताः भवन्ति स्म वज्रात्। अतः वज्रात् ते भीताः, तदर्थमस्ति पर्वतानां भयं वज्रात्। एतत् सर्वे जानीयुः, तथापि ये न जानन्ति तेषां कृते इति किञ्चित् उक्तं। भयं वज्रात्, साधूनां दुर्जनात् भयम्। एवं तर्हि पादपानां कस्मात् भयं? वातात् भयम्। अथवा एवमपि प्रश्नं कर्तुं शक्यते, वातात् केषां भयम्? अत्र एकैक अस्मिन् श्लोके इति न, यस्मिन् कस्मिन्नपि श्लोके एकस्य पदस्य एतत् पादपानाम् इति उत्तरं प्राप्तव्यम्। अतः कथं प्रश्नः करणीयः इत्युक्ते केषां वातात् भयं, तदा पादपानाम् इति उत्तरम् आगच्छति। केषां वातात् भयं? पादपानां वातात् भयम्। अथवा पादपानां कस्मात् भयं? पादपानां वातात् भयम् इति एवं। पद्मानां शिशिरात् भयं, कस्मात् भयं? शिशिरात् भयम्। अथवा शिशिरात् केषां भयं? पद्मानां भयम्। पर्वतानां वज्रात् भयं, वज्रात् केषां भयं? पर्वतानां भयम्। एवं साधूनां दुर्जनात् भयं, साधूनां कस्मात् भयम् अथवा केभ्यः इत्यपि वक्तुं शक्नुमः। दुर्जनात् इति एकवचनम् अस्ति इत्यतः कस्मात् इति प्रश्नः। यथा कस्मिन् वचने यस्मिन् वचने अस्ति उत्तरं, तस्मिन् वचने एव वयं प्रश्नं कुर्यामः। यथा इदानीं पादपानां भयं वात, पादपानाम् इति बहुवचनम् अस्ति इत्यतः कस्य वातात् भयम् इति न पृच्छामः। अत्र केषाम् इति प्रश्नः अपि बहुवचने एव भवेत्। केषां वातात् भयं, पादपानां वातात् भयम् इति एवं प्रश्नः कर्तव्यः। एवं साधूनां दुर्जनात् भयं, साधुः साधु साधवः इति गुरुशब्दवत् चलति। साधूनामिति षष्ठी विभक्तिः एकवचनं। सर्वमपि अत्र पादपानां, पद्मानां, पर्वतानां, साधूनां। पद्ममिति नपुंसकलिङ्गं, पादपः पर्वतः इति पुल्लिङ्ग, साधु इति पुल्लिङ्ग, उकारान्त पुल्लिङ्ग। दुर्जनात् भयम्। अतः एवम् एतादृश प्रश्नाः भवितुमर्हन्ति, अत्यन्तसरलाः प्रश्नाः परीक्षार्थम्। सर्वत्रापि अत्र पञ्चमी अस्ति। यथा भयं
कस्मात् भयं भवति, कस्मात् भीतिः भवति, तस्मात् भीतिः, चोरात् भीतिः, चोरात् भयम्। अतः एतादृशसन्दर्भे अत्र पञ्चमी विभक्तिः भवति। अत एव अत्र वज्रात्, वातात्, शिशिरात्, दुर्जनात् इति अस्ति, पञ्चमी विभक्तिः भवति। एतत् सर्वं प्रायः ये कोविदपर्यन्तं ये पठितवन्तः ते जानन्ति, सर्वेपि तादृशाः एव अत्र स्युः इति चिन्तयामि। अग्रे गच्छामः। भावार्थः। वायुकारणात् वृक्षाः भयम् अनुभवन्ति। अत्र वातात् इति अस्ति। वायुकारणात् वृक्षाः भयम् अनुभवन्ति। पादपानां भयं वातात् इति अस्ति। भवति इति वक्तव्यम्, अनुभवन्ति। पद्मानां शिशिरात् भयं, पद्मानि शिशिरात् शीतकालात् भीतिम् अनुभवन्ति। पर्वतानां भयं वज्रात्, पर्वताः वज्रायुधात् भीताः भवन्ति। साधूनां दुर्जनात् भयं, साधवः सत्पुरुषाः इत्यर्थः, दुर्जनात् भीतिम् अनुभवन्ति इति स्पष्टम् अभवत् इति चिन्तयामि। अग्रिमश्लोकं गच्छामः। पादाभ्यां न स्पृशेदग्निं गुरुं ब्राह्मणमेव च, नैव गां च कुमारीं च न वृद्धं न शिशुं तथा। पादाभ्यां न स्पृशेत् अग्निं गुरुं ब्राह्मणम् एव च, न एव, अत्र पदविभागः, न एव, नैव, वृद्धिसन्धिः, नैव गां च कुमारीं च न वृद्धं न शिशुं तथा। अत्र पदविभागः स्पृशेत् अग्निम् इत्यत्र पदविभागः, ब्राह्मणम् एव, न एव इति त्रिषु स्थानेषु पदविभागः। पादाभ्यां न स्पृशेत् अग्निं गुरुं ब्राह्मणम् एव च, न एव गां च कुमारीं च न वृद्धं न शिशुं तथा। अत्र अग्निः वह्निः इति दत्तम्, अन्यत् किं, सर्वं सरलमेव अस्ति। अतः शिशुः जानन्ति, इतोपि वक्तव्यं चेत् अर्भकः इति, शिशु इत्येव सरलं पदम्, अतः अन्यत् किमपि पदम् अत्र न दत्तं। स्पृशेत्, स्पर्शं कुर्यात्, न स्पृशेत्, स्पर्शं न कुर्यात्। अग्निः वह्निः कठिनपदार्थः। पादाभ्यां न स्पृशेत् अग्निं गुरुं ब्राह्मणम् एव च, न एव, नैव, गां च कुमारीं च न वृद्धं न शिशुं तथा। न स्पृशेत् अथवा स्पृशेत्, अत्र न स्पृशेत्, काभ्याम् अथवा केन, पादाभ्यां न स्पृशेत्। कं न स्पृशेत् इति अत्र बहवः विषयाः सन्ति। कं न स्पृशेत् अथवा के न स्प्रष्टव्याः, केषां स्पर्शः न करणीयः, के न स्प्रष्टव्याः। पश्यतु, एवं न स्पृशेत् इत्यस्यैव भिन्न भिन्न प्रकारेण वक्तुं शक्नुमः। के न स्प्रष्टव्याः, केषां स्पर्शः न करणीयः इति भिन्न भिन्न प्रयोगः। पादाभ्यां न स्पृशेत्, कं न स्पृशेत्, अग्निं न स्पृशेत्, गुरुं न स्पृशेत्, ब्राह्मणं न स्पृशेत्, गां न स्पृशेत्। नैव इत्युक्ते न स्पृष्टव्यम् एव, नैव नैव इत्युक्ते सर्वथा इति, तथा एव कारेण। गां न स्पृशेत्, कुमारीं न स्पृशेत्, वृद्धं न स्पृशेत्, शिशुं न स्पृशेत्। सामान्यतः वयं जानीमः, इदानीम् अकस्मात् पुस्तकस्य ज्येष्ठानां पादस्पर्शः भवति चेत् वयम् एकवारं नमस्कारं कुर्मः। एवम् अस्माकम् अपि सा पद्धतिः अस्ति। अत्र बहवः विषयाः लिखिताः सन्ति।
के न स्पृष्टव्याः अथवा केषां स्पर्शः न करणीयः अन्वयं पश्यामः पादाभ्याम् अग्निपादाभ्यां वा पादेन वा अत्र पादाभ्याम् इति अस्ति किमपि अग्निं गुरुं ब्राह्मणं च न स्पृशेत् अग्निं गुरुं ब्राह्मणं च न स्पृशेत् नैव गाम् एवं समानः एव अर्थः पुनः द्वितीयवाक्यं स्पष्टता निमित्तं कृतं नैव गां न कुमारीं न वृद्धं तथा शिशुं च नैव न एव स्पृशेत् तत्र अस्ति नैव इति पुनरपि लिखितं न स्पृष्टव्यम् एते सर्वे आदरणीयाः पूजास्थाने विद्यमानाः एते सर्वे अतः एते सर्वे पादाभ्यां न स्पृष्टव्याः के न स्पृष्टव्याः अग्निः गुरुः अतः के न स्पृष्टव्याः इति अहं पृच्छामि चेत् के इति प्रथमान्तं तत्र कः कौ के इति अतः एव तदा उत्तरमपि अग्निम् इति न भवेत् अग्निः इति भवति अतः अग्निः गुरुः ब्राह्मणः गौः गाम् इति द्वितीय एकवचनं गौः कुमारी वृद्धः शिशुः एते सर्वे न स्पृष्टव्याः काभ्यां पादाभ्यां न स्पृशेत् अग्निं न स्पृशेत् गुरुं न स्पृशेत् ब्राह्मणं न स्पृशेत् गां न स्पृशेत् कुमारीं न स्पृशेत् वृद्धं न स्पृशेत् शिशुं न स्पृशेत् इति अर्थ एते सर्वे अर्थाः ज्ञाताः कुमारी लघुबालिका दुर्गास्वरूपिणी इति वदामः अतः सापि न स्पृष्टव्यः ज्येष्ठः वृद्धः न स्पृष्टव्यः गुरुः शिशुः न स्पृष्टव्यः पादाभ्याम् इति अत्र अर्थः पादाभ्याम् अग्निं गुरुं ब्राह्मणं च न स्पृशेत् नैव गाम् एतद् एवमपि वक्तुं शक्यते गां कुमारीं वृद्धं शिशुं च नैव स्पृशेत् इति तत्र नैव स्पृशेत् एवमपि अत्रापि अन्वयः कर्तुं शक्यः कथमपि अन्वयं कुर्मः चिन्ता नास्ति एते सर्वे न स्पृष्टव्याः काभ्याम् इत्युक्ते पादाभ्याम् पादाभ्यां न स्पृशेदग्निं गुरुं ब्राह्मणमेव च नैव गां च कुमारीं च न वृद्धं न शिशुं तथा अत एव अस्माकं प्रातःस्मरणे पादस्पर्शं क्षमस्व मे इति वयं वदामः वयं भूमौ अटामः अस्माकं पादस्पर्शः भवति अन्यथा गतिः नास्ति अतः प्रातरुत्थाय प्रातःस्मरणे पादस्पर्शं क्षमस्व मे अस्तु इदानीम् अस्य अत्र बहु सरलम् अस्ति अतः बहु किमपि भावार्थः न लिखितः पादाभ्यां वह्निं गुरुं ब्राह्मणं धेनुं कुमारीं अत्र गौः इत्यस्य धेनुः इति उकारान्त शब्दः धेनुं कुमारीं वृद्धं शिशुं च नैव स्पृशेत् अथवा एतेषां स्पर्शः पादाभ्यां नैव कर्तव्यः नैव करणीयः इति भावार्थः अस्ति स्पृशेत् इति विधिलिङ्ग् स्पृशति स्पृशति इति वर्तमानकालः अत्र स्पृशेत् इति विधिलिङ्गलकारः प्रथमपुरुषः एकवचनम् अस्तु वयमद्य 5 श्लोकान् पठितवन्तः इदानीं यदि सन्देहाः सन्ति तर्हि पृच्छन्तु किमपि प्रष्टव्यमस्ति चेत् प्रष्टुमर्हन्ति पूर्णिमा भगिनी अस्ति वा पूर्णिमा श्रूयते वा आं भगिनि श्रूयते हा क्वश्चन् आन्सर्स् मध्ये QA तत्र प्रश्नानि सन्ति सन्ति वा हा तं अन्म्यूट् करोमि किम् अत्र क्वश्चन् एण्ड् आन्सर् मम न दृश्यते खलु अस्तु हा क्वश्चन् एण्ड् आन्सर्स् चाट् मध्ये अस्ति वा न भगिनि उपरि Q&A इति अस्ति
सत्यं तदेव न आगतं मम अत्र। कः पृष्टवान् तं अन्म्यूट् करोमि किम्? हा करोतु। अत्र मम Q&A एव न दृश्यते। अहमेव करोमि। राधा भगिनी वा? राधा आं भगिनी, नमस्कारः भगिनी। नमस्ते भगिनी। PDF स्लैड्स् न स्थापितं भगिनी। स्थापितवन्तः वा? अहं वदामि तद् किम् प्रायः वर्गः दशम एकादश द्वादश भगिनी। वीडियो अस्ति, PDF मात्रं न लब्धं वा? अहं आं सूचयामि भगिनि। अस्तु PDF भगिनी। सर्वदा PDF स्थापयन्ति वा? आं स्थापयन्ति, किन्तु दशम एकादश द्वादश वर्गः मात्रं न लब्धं भगिनी। ओहो, इदानीं येषु लेटेस्ट् किल तत् सूचयामि। तत्र किन्तु प्रायः वीडियो अस्ति किञ्चित् भगिनी, वीडियो अस्ति। अस्ति, अस्तु। तत्र प्रायः कतिचन दोषाः आसन्, मुद्रणदोषाः। प्रायशः तदर्थं ते न स्थापितवन्तः। अहं वदामि भगिनि, तत् सूचयामि। धन्यवादः भगिनी। सूचयामि। अस्तु, धन्यवादः। तत्र शुद्धीकृत्य एव, यतः एकवारम् अप्लोड् कुर्मः चेत् अस्माकमपि अनवधानात् लघु लघु दोषाः भवन्ति। अतः कृपया तद् अहं वदामि। अतः अहं न करोमि तद्, व्योमजनाः कुर्वन्ति। अहं सूचयामि। हा, अन्यः अत्र मम नमस्ते भगिनी। नमस्ते। अद्यतनकक्षायाः प्रथम श्लोके एकं पदम् अस्ति। तत्र दोषः अस्ति वा न इति अहं न न न दोषं किमपि नास्ति। परीवादम् इति, तत्र कुतः तत्र परी इति दीर्घः दृश्यते? परिवादम् इत्यपि पदम् अस्ति खलु, परीवादम् इति। किमर्थमिति अहमपि न जानामि, दृष्ट्वा अस्तु वक्तव्यं। अस्तु नाम नाम किञ्चित् कोशं दृष्ट्वा अस्तु। तदहं ह्यः वक्तुम् इष्टवती आसं वस्तुतः। सर्वेषां निमित्तम् एकं वदामि। किन्तु तत्र पश्यन्तु, परिहासः एकक्षणं महोदय, कृपया सर्वेषां कृते अहं वदामि। संस्कृतकोश.com कृपया भवन्तः एतद् ऐप् स्थापयन्तु। SANSKRIT संस्कृतकोश.com एतद् उद्घाटयति चेत् सर्वेषां पदानां विवरणं लभ्यते, बहु सम्यक् लभ्यते। अस्माकं हस्ते एव प्रपञ्चः अस्ति। जानन्ति वा भवन्तः? न, अहं न जानामि। नाम किं? संस्कृतकोश.com एतत् ऐप् अपि अस्ति वा? आमां, तद् इन्स्टाल् करणीयं। SANSKRIT संस्कृतकोश.com सर्वे स्थापयन्तु। यतः इदानीम् एक क्लास् एव प्रतीक्षणीयं नास्ति। किमपि सन्देहः भवति, वयमपि बहुधा पश्यामः। तत्र किं बहु विवरणं लभ्यते। केवलम् एकः अर्थः इति न, कस्मिन् अर्थे अस्ति अथवा इदानीम् उदाहरणार्थं परिवाद एव भवान् स्थापयति चेत्, उदाहरणार्थं दम इति स्थापयति चेत् बहु अंशाः तत्र आगच्छन्ति। तद् भवान् स्थापयतु ऐप्। मयापि दृष्ट्वा एव वक्तव्यं। कदाचित् कुत्रचित् पदद्वयमपि भवितुम् अर्हति, द्रष्टव्यं मया। किन्तु यतः परिहासं, तत्र तु परिहासम् इति न। आमां तत्र अन्यत् किमपि एतत् स्यात्, किमपि विशेष एतत् स्यात्। यथा इदानीं कुत्रचित् वयं श्लोकेषु किमपि पठामः,
कुत्रचित् दीर्घः भवति किन्तु अत्र न एतत् परिवाद इत्यत्र मयापि द्रष्टव्यं कुत्रचित् व्याकरणांशे कुत्रचित् अग्रे रकारः अस्ति चेत् उदाहरणतः राघवः इति किमपि अस्ति चेत् पूर्वमपि र अस्ति चेत् तदा दीर्घः भवति एकसूत्रकारणतः दीर्घः भवति तत्र सर्वत्र तथैव भवति तद् एकं सूत्रमस्ति ड्रलोपे पूर्वस्य दीर्घोणः इति किन्तु अत्र तथा न स्यात् मया द्रष्टव्यम् यतः अत्र अग्रे रकारः नास्ति अत्र विशेषविधानम् अन्यत् किम् अस्ति वा द्रष्टव्यम् अथवा पदमेव तथा अस्ति वा द्रष्टव्यम् अस्तु आचार्य अस्तु धन्यवादः अन्यः कोऽपि अस्ति वा महोदय सत्यं तत् श्रूयते किल आमां लक्ष्मीनारायण महोदय हा लक्ष्मण सत्यं तत् परिवादः तत्र दत्तमस्ति परिः प्लस् वद् प्लस् भावे घञ् उपसर्गस्य घञ् इति दीर्घः दोषाल्लासः कुत्सा निन्दा जुगुप्सा इत्यादि अर्थ गिवन् दत्तमस्ति तत्र भवान् कुत्र दृष्टवान् एतद् तत् संस्कृतकोशः सत्यं तत्रैव अस्ति भवान् कुतः महोदय लक्ष्मीनारायण महोदय कुम्ठा अस्तु तदेव तद् बहु सम्यक् अस्ति वस्तुतः मया एव तद् एप् न स्थापितं मम दूरवाण्या एप् अस्ति इदानीं दृष्टं पश्यतु गुरुः अस्माकं गुरुः मोबैल् मध्ये एव अस्ति सम्यक् परन्तु ठाणानगरे वसामि इदानीं महाराष्ट्रे ठाणानगरे वसामि इदानीं कर्णाटके नास्ति अस्तु भवान् कर् अस्ति बस्तिकर् आमाम् अस्तु धन्यवादः अन्य कोऽपि अस्ति वा नो चेत् वयं स्थगयामः प्रायः न भगिनी अन्य कोऽपि नास्ति अस्तु अद्य वयं कक्षां समापयामः सर्वेभ्यः धन्यवादः आगामि सप्ताहे पुनः मिलामः